मित्रों, आपका स्वागत है आपके अपने चैनल लर्न फॉर ह्यूमैनिटी विद सीबी मिश्रा में। आज हम श्रीमद् भागवत महापुराण के महात्म्य का छठा अध्याय का पाठ करेंगे। अथ षष्ठो अध्याय। कुमारावचुः अथ ते संप्रवक्ष्याम सप्ताहश्रवणे विधिं सहायैव सुरभिश्चैव प्रायः साधो विधि स्मृतः दैवज्ञं तु समाहूय मुहूर्तं पृच्छय यत्नतः विवाहे यादृशं चित्तं तादृशं परिकल्पयेत। नभस्य आश्विनोर्जौ च मार्गशीर्षः शुचिर्नवा इति मासा कथारम्भे सूत्राणां मोक्षसूचका मासानां विप्र हेयानि तानि त्याज्यानि सर्वथा सहायश्चेतरि तत्र कर्तव्यासोऽद्य माश्च। ये देशे देशे तथा सेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः दूरे हरिकथाः केचित् रेचाच्युत कीर्तनाः श्रियः शूद्रादयो ये च तेषां बोधो यतो भवेत्। देशे देशे विरक्ता जे वैष्णवा कीर्तन उत्सुकाः तेष्वेष्व पत्रं प्रेष्यं च लेखनमितिरितं सतां समाजो भविता सप्तरात्रं सुदुर्लभः आपूर्वरस रूपैव कथा तत्र भविष्यति। श्रीमद्भागवती उषपानाय रसलम्पटाः भवन्तस्य तथा शीघ्रम् आयात प्रेमतत्पराः नावकाशः कदाचिच्चेदिनमात्रं तथापि तु सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभः। एका एव मा कारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत। तीर्थे वापि वने वापि गृहे वा श्रवणं गतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत्। अर्वावपचन्हर्तो यज्ञास्तोरण्यानि प्रमेलयेत। कर्तव्यो मंडपः प्रोचैः कदलीखण्डमण्डितः प्रफुल्लफलपुष्पदलैर्विघ्नाग्नितानेन विराजितः चतुर्दिक्षु ध्वजारोपो बहुसम्पद्विराजितः उच्चैः सप्तैव लोकाश्च कल्पनीया सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीया प्रबोध्य च पूर्व तेषाम् आसनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यम् आसनं परिकल्पयेत। उदमुखो भवेत् वक्ता श्रोता वै प्राङ्मुखस्तथा प्राङ्मुखश्चेत् भवेद्वेत्ता श्रोता चोन्मुखस्तथा अथवा पूर्व दिग्गेया पूज्य पूजक मध्यतः श्रोतृमाणाम् आगमे प्रोक्तो देशकालादि कोविदै विरक्तो वैष्णवो विप्रो वेदशास्त्र विशुद्धि कृत
एतात् दृष्टान्त कुशलो धीरो वक्ता कार्योति निष्प्रियः अनेक धर्म विभ्रांता त्रैंडाः पाखंडवादिनः सुखशास्त्र कथोच्चारे त्याज्यास्ते यदि पंडिता भक्तु पार्श्वे सहायार्थमन्यः स्थाप्य तथाविधः पंडितः मनसयक्षेत्ता लोकबोधन तत्परः वक्ता क्षौरं प्रकर्तव्यं जिनादर्वाग्ब्रताप्ते अरुणोदयसौ निर्वत्य शौचं स्नानं समाचरेत् नित्यं संक्षेपतः कृत्वा संध्यापाद्यं स्वं प्रयत्नतः कथा विघ्न विधाताय गणनार्ण्यं हृदं प्रपूजयेत् पितॄन् संतर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकृत्यं तत्र स्थाप्यो हरिस्तथा कृष्णमुद्दिश्य मंत्रेण चरेत् पूजा विधिं क्रमात् प्रदक्षिणा नमस्कारान् पूजान्ते स्तुतिमाचरेत् संसार सागरे मग्नं दीनं मां करुणानिधे कर्ममोह गृहीतांगं मामुद्धर भवार्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीप समन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत् स्तुति प्रसन्न चित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्षतः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नैव कर्तव्यो दासोऽहं तव केशव एवं दीनवचः प्रोच्य वक्तारं चाथ पूजयेत् संपूज्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत् सुखरूप प्रबोधज्ञ सर्वशास्त्र विशारद एतत् कथा प्रकाशेन मदज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा सप्तरात्रं यथाशक्त्या धारणीयः स एव हि वर्णं पंचविप्राणां कथा भंगनिवृत्तये कर्तव्यं तैर्हरेर्जाप्यं द्वादशाक्षर विद्यया ब्राह्मणान् वैष्णवान् नाम बान्धवान् सुता कीर्तनकारिणः नत्वा संपूज्य दत्ता यः स्वमानसमाविशेत् लोकविधत्त नागारपुत्रचिन्तां व्युदस्य च कथाचित्तः शुद्धमतिः स लभेत् फलमुत्तमम् आसूर्योदयमारम्भ सार्ध विग्रह सार्धव्रीप्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमता कथा विरामः कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथामनु कार्यं वै कीर्तनं वैष्णवैस्तथा मलमूत्र दयार्थं हि लब्ध्वाहारः सुखावः हविष्यान्नेन कर्तव्यो एकवारं कथार्थिना उपोष्य सप्तरात्रं वै शक्तिश्चे शृणुयात् तदा
घृतपानं पयःपानं कृत्वा वै शृणुयात् सुखं फलहारेण वा भाव्यमेकं भुक्तेन वा पुनः सुखसाध्यं भवेत् यद्यु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथाश्रवणकारकं नोपवासो वरः प्रोक्तः तथा न करो यदि सप्ताह व्रतीनां पुंसां नियमाः शृणु नारद विष्णुदीक्षा विहीनानां नाधिकार कथाश्रये ब्रह्मचर्य मधः सुक्तिः पत्रावल्यां च भोजनं कथा समाप्तौ भुक्तिं च कुर्यान् नित्यं कथावृत्ति द्विदलं मधु तैलं च गरिष्ठान्नं तथैव च भावदृष्टं पयोर्षितं यहवा नित्यं कथावृत्ति कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेच्च कथावृत्ति वेदवैष्णवविप्राणां गुरुगो व्रतीनां तथा स्त्रीराजमहतां निन्दां वर्जयेयः कथावृत्ति रजस्वलान्त्य नम्लेक्ष पतित भ्रातकैस्तथा द्विज द्विवेद बातैश्च न वदेद्यः कथावृत्ति सत्यं शौचं दया मौनम् आर्जवं विनयं तथा उदारमानसं तद्वदेवं कुर्यात् कथावृत्ति दरिद्रस्य क्षयी निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम् अपुष्पा काकवन्ध्या च वन्ध्याजा च मृतार्पका शबद्भर्वा च जानारी तथा श्राव्या प्रयत्नतः एतेषु विधिना श्राव्ये तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधि मुद्यापनमाचरेत् जन्माष्टमी व्रतमिमं कर्तव्यं फलकाङ्गिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः श्रवणेनैव पूतास्ते निष्कामा वैष्णवा यतः एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तथा पुस्तकस्य च भक्तु च पूजाकार्यातिभक्तितः प्रसाद तुलसी माला श्रोतृभ्यश्चापदीयतां मृदङ्गताल ललितं कर्तव्यं कीर्तनं ततः जय शब्दं नमः शब्दं शंख शब्दं चकारेत् विप्रेभ्यो वाचकेभ्यश्च वित्तमन्नं च दीयताम्। विरक्तश्चे भवेत् श्रोता गीतावाच्या परेहनि गृहस्य चेत् तदात् होमः कर्तव्य कर्मशान्तये प्रतिश्लोकं तु जुह्वा द्विजिना दशमस्य च पायसं मधु सर्पिश्च तिलन्नादि संयुतम् अथवा हवनं कुर्यात् यत्राव्यां सुक्त समाहितः तन्मया पुराणस्य परमस्य च तत्त्वतः होमासक्तौ बुधो होमं दद्यात् फलसिद्धये नाना छिद्रनिरोधार्थं न्यूनताधिकतानयो दोषयो प्रशमार्थं च पठेन्नमसहस्रकं तेन स्यात् फलं सर्वं नास्यात् माधरिकं यतः 12 ब्राह्मणान् पश्चात् भोजयेत् मदुपायसै दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमितं स्वर्णहिसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं विलिखितं ललिताक्षरं सम्पूज्या वाहनात् जैश्चुचारैः च दक्षिणं वस्त्रभूषणगन्धाद्यै पूजिताय जतात्मने आचार्याय सुदीर्घ
त्वा मुक्तः स्यात् भवबन्धनै एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं च श्रीमद्भागवतं शुभं धर्मकार्मार्थ मोक्षाणां साधनं स्यात् संशय कुमारावुचु ते कथं सर्व किं भूयः श्रोतुमिच्छसि श्रीमद्भागवती नैव मुक्ति भुक्ति करे स्थिते सुत उवाच इत्युक्त्वा ते महात्मानः रोचुर्भगवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनी शृणुतां सर्वभूतानां सप्ताहं नितात्मना यथाविधि ततो देवं तुष्टुभुः पुरुषोत्तम तदन्नते ज्ञानवैराग्यभक्तीनां पुरुषता परा तारुण्यं परमं चाभून् सर्वभूतमनोहरं नारदस्य कृतो कृतार्थो भूतसिद्धे स्वीये मनोरथे पुलकितकृत सर्वांग परमानंद संभृक एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेम भगवत्या वाचा तानुवाच कृतांजलिः नारद उवाच धन्योऽस्मन् अनुदितोऽस्मि भवद्भिः करुणात्परै अद्य मे भगवान् लब्धः सर्वपापहरो हरिः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधना वैकुण्ठस्थो यतः कृष्ण श्रवणादस्य लभ्यते सुत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवो च मे परिभ्रमन् समायातः सुको योगेश्वरस्तथा तत्राजजौ खोडसवार्षिकस्तथा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमा कथावसाने निजलाभपूर्णः प्रेषणा पठन् भागवतं शनैः दृष्ट्वा सदस्या परमोरुतेजसं सद्यः समुत्थाय दशुर्महासनं प्रीत्या सुरर्पितः सम्पूजयत्सुखं स्थितो वदत् संशृणु मलागिरं त्रिशुकुवाच निगम कल्पतरोर्गलितं फलं सुखमुखात् मृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भूयि भावुका धर्म रोज्जित कैतवोत्र परमो निर्मत्साराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो ह्यवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वै शृण्वानां धनं यस्मिन् पारमहंस्यमेव बलं ज्ञानं वरं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तत्शृण्वन् पठन् विचारपरणो भक्त्या विमुच्येत नरः सर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सद्भाग्या मा मुञ्चत् कहिञ्चित् उत उवाच एवं ब्रुवाणे सतीवादरायणौ मध्ये सभायां हरिराविरासितः प्रह्लाद बलयुद्ध फाल्गुनादिभिः व्रतः सुरर्षि तं पूजयन्तान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रस्तदा नमो भवान्या
नमो भवान्या कमलासनस्तु तत्रागमनकीर्तनदर्शनाय प्रह्लादस्तारधारी तरलगति तया चोद्धवकांस्तिधारी वीणाधारी सुरसेवी स्वरकुशलतया राग कर्ता अर्जुगूनभूत इंद्रो अबाधीन मृदंगम जय जय सुकरा कीर्तनेति कुमारा यत्ताग्रे भावभक्ता सरसर चनाया व्यास पुत्रो बभूव ननर्त मध्ये विक्रमेव तत्र भक्त्यादिकानां नटवत्सु जे तेजसाम् अलौकिकं कीर्तन मेतदीक्ष्य हरिः प्रसन्नो किवचनो उर्वी मत्तो वरं भाववृतान्तवृणध्वं प्रीतः कथा कीर्तनतोऽस्मि साम्प्रतम् श्रुत्वेति तद्वाक्य मति प्रसन्ना प्रेमाद्रचित्ता हरि सुचिरे ते नगांगधातु सर्वभक्तैर्रेभिस्त्वया भाव्य मिति प्रयत्नात् मनोरथोऽयं परिपूरणीय त्वयेति चोक्त्वा अन्तर्धीयतामुच्युत ततो अनवमत्तरे शृणेषु नारदस्तथा सुखादीनपि तापसांश्च अथ प्रहर्षा परिनष्टमोहा सर्वे वपुः पीतकथामृतास्ते भक्तिः सुताभ्यां सहरक्षिता सा शास्त्रे स्वकीयेऽपि सदा तदा सुखेन अतो हरिर्भागवतस्य सेवना चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदा हितानां मायापिशाचि परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्हति। शौनक उवाच सुखे नोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षये कदा नार्झै छिन्दन्ति मे संशयं च्युतं किमं सुत उवाच आकर्ण्यध्यान निर्गमान्तिं साधिगते कलौ नवमीतो नभस्य च कथारम्भं सुको अकरोत् परीक्षित श्रवणान्ते च कलौ वर्ष शतद्वये शुद्धे शुचौ नवम्यां च धेनुजो अकथयत् कथां तस्मादपि कलौ प्राप्ते 300 गते सति उरुजे सिते पक्षे नवम्यां ब्रह्मणः सुता इत्येतत्ते समाख्यातं यत् पृष्टोऽहं त्वया नयः कलौ भागवती वार्ता भवरोग विनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्ते कहेतु मिह भक्ति विलासकारी संतः कथानकमिदं पिबतादरेण लोके हि तिर्यक् परिसीद सेवया हि किं स्वपुरुषमपि वीक्ष्य वासहस्तं वदति यमः किरतस्य कर्णमूले परिहर भवत् कथासु मत्तान् प्रभु रहमन्य नृणां न वैष्णवानाम् असारे संसारे विषय विष संगाकुलधियः क्षणार्धं क्षेमार्थं पिबत सुख गाथा तुलसुधां किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सित कथे परीक्षित साक्षी यश्रवण गत मुक्तियुक्ति कथने रस प्रवाह संस्थने तेन श्री सुखे नेरिता कथा कंठे सम्मध्यते जेन स वैकुंठ प्रभुर्भवेत्
इति च परम गुह्यम सर्वसिद्धांत सिद्धम सपदि निगदितं ते शास्त्रपुंजं विलोक्य जगति सुख कथा तो निर्मलम नास्ति किंचित प्रिय परसुख हेतुर द्वादश स्कंध सारम एताम यो नियत तया शृणोति भक्त्या यश्चैनां कथयति शुद्ध वैष्णवाग्रे तौ सम्यग विधि करणात् फलं लभेते यथार्थतयान्न हि भुवने किमप्यसाध्यम्। अष्टमोऽध्याय। ओम वंशी विभूषितकरा नवनीरनाभात् पीताम्बरविम्बराधुष्टात् पूर्णेन्दुसुन्दरमुखाधर्मिनेत्रात् कृष्णात् परं किमपि तत्त्वहं न जाने। वसुदेवसुतं देवं कंसारूढमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ओम शांति शांति शांति।